श्री हयग्रीवस्तोत्रम् श्री गणेशाय नमः। श्रीमान वेंकटनाथार्य कवितार्किक केसरी वेदांताचार्य वर्यो में सन्निधत्तां सदा हृदि। ज्ञानानंदमयं देवं निर्मलस्फटिकाकृतिम् आधारं सर्वविद्यानां हयग्रीवमुपास्महे। स्वतः सिद्धं शुद्ध स्फटिकमणिभूभृत्प्रतिभटं सुधासध्रीचिरभिर्द्युतिभिर्वदात त्रिभुवनम्। अतन्तैस्त्रय्यन्तैरनुविहितहेषा हलहलम् हताशेषावद्यं हयवदनमीडे महिमः। समाहारः साम्नां प्रतिपदमृचां धाम यजुषां लयः प्रत्यूहानां लहरिविततिर्बोधजलधेः। कथादर्पक्षुभ्यत्कथककुलकोलाहलभवम् हरत्वन्तर्ध्वान्तं हयवदनहेशाहलहलः। प्राची सन्ध्या काचिदन्तर्निशाया प्रज्ञादृष्टेरञ्जनक्षीरपूर्वा वक्त्री वेदाम्भातुमेवाजिवक्त्रा वागीशाख्या वासुदेवस्य मूर्तिः। विशुद्धविज्ञानघनस्वरूपं विज्ञानविश्राणनबद्धदीक्षं दयानिधिं देहभृतां शरण्यं देवं हयग्रीवमहं प्रपद्ये। अपौरुषेयैरपि वाक्प्रपञ्चैर्द्यापीते भूतिमदृष्टपारां स्तुवन्नहं मुग्ध इति त्वयैव कारुण्यतो नाथ कटाक्षणीयः। दाक्षिण्यरम्या गिरिशम्यमूर्तिर्देवी सरोजासनधर्मपत्नी व्यासादयोऽपि व्यपदेशवाचः स्फुरन्ति सर्वे तव शक्तिलेशैः। मन्दो भविष्यन्नियतं विरिञ्चो वाचां निधेवाञ्छितभागधेयः। दैत्यापनीतान् दयर्येव भूयोऽप्यध्यापयिष्ये निगमान् न चेत्त्वं। वितर्कडोलां व्यवधूय सत्त्वे बृहस्पतिं वर्तयसे यतस्त्वं। तेनैव देवत्रिदशेश्वराणां पृष्ठ दोलायितमाधिराज्यम्। अग्नौ समिद्धार्चिषि सप्ततन्तो रातस्थिवान्मन्त्रमयं शरीरम्। अखण्डसारैर्हविषां प्रदाने राप्यायनं व्योम सदां विधत्से। यन्मूलभिदृक्प्रतिभाति तत्त्वं या मूलमान्याय महाद्रुमाणां तत्त्वेन जानन्ति विशुद्धसत्त्वा तामक्षरामक्षरमात्रिकां ते। अव्याकृताद्व्याकृतवानसि त्वां नामानि रूपाणि च यानि रूपम्। शंसन्ति तेषां चरमां प्रतिष्ठां वागीश्वरत्वां त्वदुपज्ञवाचः। मुग्धेन्दुनिश्यन्दमिलोभनीयां मूर्तिं तवानन्दसुधाप्रसूतिं विपश्चितश्चेतसि भावयन्ते वेलामुदारोमिव दुग्धसिन्धोः। मनोगतं पश्यति यः सदा त्वां मनीषिणां मानसराजहंसं। स्वयं पुरो भावविवादभाजः विङ्कुर्वते तस्य किरो यथार्हम्।
अपि क्षणार्थं कलयन्ति ये त्वां माप्लावयन्तं विशदैर्मुक्यूखैः वाचां प्रवाहैर्निवारितैस्ते मन्दाकिनीं मन्दयितुं क्षमन्ते स्वामिन् भवद्ध्यानसुधाभिषेकान् त्वहन्ति धन्या पुलकानुबन्धम् अलक्षिते क्वापि निरूढमूलं मङ्गे शिवानन्दथुमङ्कुरन्तं स्वामिन् प्रति चाहृदयेन धन्यास्त्वज्ञानचन्द्रोदयवर्धमानम् अमान्तमानन्दपयोधिमन्तः पयोभिरक्षणां परिवाहयन्ति स्वैरानुभावास्त्वदधीनभावाः समृद्धवीर्यास्त्वदनुग्रहेण विपश्चितो नाथ तरन्ति मायां वैहारिकीं मोहनपिच्छिकां ते प्राग्निर्मितानां तपसां विपाकाः प्रत्यग्निः श्रेयससम्पदो मे समेधिशीरंस्तव पादपद्मे संकल्पचिन्तामणयः प्रणामाः विलुप्तमूर्धन्यलिपिक्रमाणां सुरेन्द्रचूडापदलालितानां त्वदङ्घ्रिराजीवरजः कणानां भूयान् प्रसादो मयि नाथ भूयात् परिस्फुरन्नूपुरचित्रभानु प्रकाशनिर्धूततमोऽनुषङ्गां पदद्वयीं ते परिचिन्महेन्तः प्रबोधराजीवविभातसन्ध्यां त्वं किङ्करालकङ्करणोचितानां त्वयैव कल्पान्तरपालितानां मञ्जुप्रणादं मणिनोपुरं ते मञ्जूषिकां वेदगिरां प्रतीमः सञ्चिन्तयामि प्रतिभा दशास्थान् सन्धु क्षयन्तं समयप्रदीपान् विज्ञानकल्पद्रुमपल्लवाभं व्याख्यानमुद्रामधुरं करन्ते चित्ते करोमि स्फुरिताक्षमालां शब्देत तरं नाथ करं त्वदीयं ज्ञानामृतोदञ्चनलम्पटानां लीलाघटीयन्त्रमिवाश्रितानां प्रबोधसिन्धोररुणैः प्रकाशैः प्रवालसङ्घातमिवोद्वहन्तं विभावये देव सपुस्तकं ते वामं करं दक्षिणमाश्रितानां तमांसि भित्त्वा विशदैर्मयूखैः सम्प्रीणयन्तं विदुषञ्चकोरान् निशामये त्वां नवपुण्डरीके शरद्घने चन्द्रमिव स्फुरन्तं दिशन्तु मे देव सदा त्वदीयाः दयातरङ्गानुचराः कटाक्षाः श्रोत्रेषु पुंसाममृतं क्षरन्तीं सरस्वतीं संसृतकामधेनुं विशेषवित्पारिषदेषु नाथ विदग्धगोष्ठीसमराङ्गणेषु जिगीषतो मे कवितार्किकेन्द्रान् जिह्वाग्रसिंहासनमभ्युपेयाः त्वां चिन्तयस्त्वन्मयतां प्रपन्न त्वामुद्गृह्णन् शब्दमयेन धाम्ना स्वामिन् समाजेषु समेधिशीय स्वच्छन्दवादा हवबद्धसूरः नानाविधानामगतिः कलानां न चापि तीर्थेषु कृतावतारः ध्रुवं तवानाथ परिग्रहाय नवं नवं पात्रमहं दयाया अकम्पनीयान्यपनीतिभेदैर्लङ्कृषीरन् हृदयं मदीयन् शङ्काकलङ्कापगमोज्ज्वलानि तत्त्वानि सम्यञ्चि तव प्रसादात्
व्याख्यामुद्रां करसरसिजैः पुस्तकं शङ्खचक्रे बिभ्रन्भिन्नस्फटिकरुचिरे पुण्डरीके निषण्णः अम्लान श्रीरमृत विशदैरंशुभिः प्लावयन् माम् आविर्भूयादनघमहिमा मानसे वागधीशः वागर्थसिद्धिहेतोः पठत हयग्रीवसंस्तुतिं भक्त्या कवितार्किककेसरिणा वेङ्कटनाथेन विरचितामेताम्। श्रीमान् वेङ्कटनाथार्यः कवितार्किककेसरी वेदान्ताचार्यवर्यो मे सन्निधत्तां सदा हृदि। ज्ञानानन्दमयं देवं निर्मलस्फटिकाकृतिम् आधारं सर्वविद्यानां हयग्रीवमुपास्महे। स्वतः सिद्धं शुद्ध स्फटिकमणिभूभृत्प्रतिभटम् सुधासध्रीचिरभिर्द्युतिभिर्वदात त्रिभुवनम् अतन्तैस्त्रय्यन्तैरनुविहितहेषा हलहलम् हताशेषावद्यं हयवदनमीडे महिमः समाहारः साम्नां प्रतिपदमृचां धाम यजुषाम् लयः प्रत्यूहानां लहरिविततिर्बोधजलधेः कथादर्पक्षुभ्यत्कथककुलकोलाहलभवम् हरत्वन्तर्ध्वान्तं हयवदनहेशाहलहलः प्राची सन्ध्या काचिदन्तर्निशाया प्रज्ञादृष्टेरञ्जनक्षीरपूर्वा वक्त्री वेदाम्भातुमेवाजिवक्त्रा वागीशाख्या वासुदेवस्य मूर्तिः विशुद्धविज्ञानघनस्वरूपं विज्ञानविश्राणनबद्धदीक्षं दयानिधिं देहभृतां शरण्यं देवं हयग्रीवमहं प्रपद्ये। अपौरुषेयैरपि वाक्प्रपञ्चैर्द्यापीते भूतिमदृष्टपारां स्तुवन्नहं मुग्ध इति त्वयैव कारुण्यतो नाथ कटाक्षणीयः। दाक्षिण्यरम्या गिरिशम्यमूर्तिर्देवी सरोजासनधर्मपत्नी व्यासादयोऽपि व्यपदेशवाचः स्फुरन्ति सर्वे तव शक्तिलेशैः। मन्दो भविष्यन्नियतं विरिञ्चो वाचां निधेवाञ्छितभागधेयः दैत्यापनीतान् दयर्येव भूयोऽप्यध्यापयिष्ये निगमान् न चेत्त्वं वितर्कडोलां व्यवधूय सत्त्वे बृहस्पतिं वर्तयसे यतस्त्वं। तेनैव देवत्रिदशेश्वराणां पृष्ठ दोलायितमाधिराज्यम् अग्नौ समिद्धार्चिषि सप्ततन्तो रातस्थिवान्मन्त्रमयं शरीरम् अखण्डसारैर्हविषां प्रदाने राप्यायनं व्योम सदां विधत्से। यन्मूलभिदृक्प्रतिभाति तत्त्वं या मूलमान्याय महाद्रुमाणां तत्त्वेन जानन्ति विशुद्धसत्त्वा तामक्षरामक्षरमात्रिकां ते। अव्याकृताद्व्याकृतवानसि त्वां नामानि रूपाणि च यानि रूपं शंसन्ति तेषां चरमां प्रतिष्ठां वागीश्वरत्वां त्वदुपज्ञवाचः। मुग्धेन्दुनिश्यन्दमिलोभनीयां
मूर्तिं तवानन्दसुधा प्रसूतिं विपश्चितश्चेतसि भावयन्ते वेलामुदारोमिव दुग्धसिन्धो मनोगतं पश्यति यः सदा त्वां मनीषिणां मानसराजहंसं स्वयं पुरो भावविवादभाजः विङ्कुर्वते तस्य किरो यथार्हम् अपि क्षणार्थं कलयन्ति ये त्वां माप्लावयन्तं विशदैर्मुक्यूखैः वाचां प्रवाहैर्निवारितैस्ते मन्दाकिनीं मन्दयितुं क्षमन्ते स्वामिन् भवध्यानसुधाभिषेकान् त्वहन्ति धन्या पुलकानुबन्धम् अलक्षिते क्वापि निरूढमूलं मङ्गेष्विवानन्दथुमङ्कुरन्तम् स्वामिन् प्रति चाहृदयेन धन्यास्त्वज्ञानचन्द्रोदयवर्धमानम् अमान्तमानन्दपयोधिमन्तः पयोभिरक्षणां परिवाहयन्ति स्वैरानुभावास्त्वदधीनभावाः समृद्धवीर्यास्त्वदनुग्रहेण विपश्चितो नाथ तरन्ति मायां वैहारिकीं मोहनपिच्छिकां ते प्राग्निर्मितानां तपसां विपाकाः प्रत्यग्निः श्रेयससम्पदो मे समेधिशीरंस्तव पादपद्मे सङ्कल्पचिन्तामणयः प्रणामाः विलुप्तमूर्धन्यलिपिक्रमाणां सुरेन्द्रचूडापदलालितानां त्वदङ्घ्रिराजीवरजः कणानां भूयान् प्रसादो मयि नाथ भूयात् परिस्फुरन्नूपुरचित्रभानु प्रकाशनिर्धूततमोऽनुषङ्गां पदद्वयीं ते परिचिन्महेन्तः प्रबोधराजीवविभातसन्ध्यां त्वं किङ्करालकङ्करणोचितानां त्वयैव कल्पान्तरपालितानां मञ्जुप्रणादं मणिनोपुरं ते मञ्जूषिकां वेदगिरां प्रतीमः सञ्चिन्तयामि प्रतिभा दशास्थान् सन्धु क्षयन्तं समयप्रदीपान् विज्ञानकल्पद्रुमपल्लवाभं व्याख्यानमुद्रामधुरं करन्ते चित्ते करोमि स्फुरिताक्षमालां शब्देत तरं नाथ करं त्वदीयं ज्ञानामृतोदञ्चनलम्पटानां लीलाघटीयन्त्रमिवाश्रितानां प्रबोधसिन्धोररुणैः प्रकाशैः प्रवालसङ्घातमिवोद्वहन्तं विभावये देव सपुस्तकं ते वामं करं दक्षिणमाश्रितानां तमांसि भित्त्वा विशदैर्मयूखैः सम्प्रीणयन्तं विदुषञ्चकोरान् निशामये त्वां नवपुण्डरीके शरद्घने चन्द्रमिव स्फुरन्तं दिशन्तु मे देव सदा त्वदीयाः दयातरङ्गानुचराः कटाक्षाः श्रोत्रेषु पुंसाममृतं क्षरन्तीं सरस्वतीं संसृतकामधेनुं विशेषवित्पारिषदेषु नाथ विदग्धगोष्ठीसमराङ्गणेषु जिगीषतो मे कवितार्किकेन्द्रान् जिह्वाग्रसिंहासनमभ्युपेयाः त्वां चिन्तयस्त्वन्मयतां प्रपन्न त्वामुद्गृह्णन् शब्दमयेन धाम्ना स्वामिन् समाजेषु समेधिशीय स्वच्छन्दवादा हवबद्धसूरः नानाविधानां गतिः कलानां
न चापि तीर्थेषु कृतावतारः ध्रुवं तवानाथ परिग्रहाय नवं नवं पात्रमहं दयाया अकम्पनीयान्यपनीतिभेदैर्लङ्कृषीरन् हृदयं मदीयन् शङ्काकलङ्कापगमोज्ज्वलानि तत्त्वानि सम्यञ्चि तव प्रसादात् व्याख्यामुद्रां करसरसिजैः पुस्तकं शङ्खचक्रे बिभ्रन् भिन्नस्फटिकरुचिरे पुण्डरीके निषण्णः अम्लान श्रीरमृतविशदैरंशुभिः प्लावयन् माम् आविर्भूयादनघमहिमा मानसे वागधीशः वागर्थसिद्धिहेतोः पठत हयग्रीवसंस्तुतिं भक्त्या कवितार्किककेसरिणा वेङ्कटनाथेन विरचितामेताम्।